श्रीचन्द्रमस्तोत्रम्। श्वेताम्बरधरः श्वेतवपुः किरीटी स्वेद्युतिर्दण्डधरो दिबाहु। चन्द्रो मृतात्मा वरदः शुशाङ्कः श्रेयासि मध्यं प्रदातु देवः। दधि सङ्केतुषाराभं क्षीरोदार्णवशम्भवम्। नमामि शशिनं सोमं शम्भुर्मुकुटभूषणम्। क्षीरसिन्धुसमुत्पन्नो रोहिणी सहितः प्रभुः। हरस्य मुकुटावासः बालचन्द्रे नमोऽस्तुते। सुधामयायतिकिरणः पोष्यन्तोषधीवनम्। सर्वानर्षहेतुं तं नमामि सिन्धुनन्दनम्। राकेशं तारकेशं च रोहिणी प्रियसुन्दरम्। ध्यायतां सर्वदोषघ्नं नमाम्यन्दुं मुमुर्मुहुः। श्वेताम्बरधरः श्वेतवपुः किरीटी स्वेद्युतिर्दण्डधरो दिबाहु। चन्द्रो मृतात्मा वरदः शुशाङ्कः श्रेयासि मध्यं प्रदातु देवः। दधि सङ्केतुषाराभं क्षीरोदार्णवशम्भवम्। नमामि शशिनं सोमं शम्भुर्मुकुटभूषणम्। क्षीरसिन्धुसमुत्पन्नो रोहिणी सहितः प्रभुः। हरस्य मुकुटावासः बालचन्द्रे नमोऽस्तुते। सुधामयायतिकिरणः पोष्यन्तोषधीवनम्। सर्वानर्षहेतुं तं नमामि सिन्धुनन्दनम्। राकेशं तारकेशं च रोहिणी प्रियसुन्दरम्। ध्यायतां सर्वदोषघ्नं नमाम्यन्दुं मुमुर्मुहुः। श्वेताम्बरधरः श्वेतवपुः किरीटी स्वेद्युतिर्दण्डधरो दिबाहु। चन्द्रो मृतात्मा वरदः शुशाङ्कः श्रेयासि मध्यं प्रदातु देवः। दधि सङ्केतुषाराभं क्षीरोदार्णवशम्भवम्। नमामि शशिनं सोमं शम्भुर्मुकुटभूषणम्। क्षीरसिन्धुसमुत्पन्नो रोहिणी सहितः प्रभुः। हरस्य मुकुटावासः बालचन्द्रे नमोऽस्तुते। सुधामयायतिकिरणः पोष्यन्तोषधीवनम्। सर्वानर्षहेतुं तं नमामि सिन्धुनन्दनम्। राकेशं तारकेशं च रोहिणी प्रियसुन्दरम्। ध्यायतां सर्वदोषघ्नं नमाम्यन्दुं मुमुर्मुहुः। श्वेताम्बरधरः श्वेतवपुः किरीटी स्वेद्युतिर्दण्डधरो दिबाहु। चन्द्रो मृतात्मा वरदः शुशाङ्कः श्रेयासि मध्यं प्रदातु देवः। दधि सङ्केतुषाराभं क्षीरोदार्णवशम्भवम्। नमामि शशिनं सोमं शम्भुर्मुकुटभूषणम्। क्षीरसिन्धुसमुत्पन्नो रोहिणी सहितः प्रभुः। हरस्य मुकुटावासः बालचन्द्रे नमोऽस्तुते। सुधामयायतिकिरणः पोष्यन्तोषधीवनम्। सर्वानर्षहेतुं तं नमामि सिन्धुनन्दनम्। राकेशं तारकेशं च रोहिणी प्रियसुन्दरम्। ध्यायतां सर्वदोषघ्नं नमाम्यन्दुं मुमुर्मुहुः। श्वेताम्बरधरः श्वेतवपुः किरीटी स्वेद्युतिर्दण्डधरो दिबाहु। चन्द्रो मृतात्मा वरदः शुशाङ्कः श्रेयासि मध्यं प्रदातु देवः। दधि सङ्केतुषाराभं क्षीरोदार्णवशम्भवम्। नमामि शशिनं सोमं शम्भुर्मुकुटभूषणम्। क्षीरसिन्धुसमुत्पन्नो रोहिणी सहितः प्रभुः। हरस्य मुकुटावासः बालचन्द्रे नमोऽस्तुते। सुधामयायतिकिरणः पोष्यन्तोषधीवनम्। सर्वानर्षहेतुं तं नमामि सिन्धुनन्दनम्। राकेशं तारकेशं च रोहिणी प्रियसुन्दरम्। ध्यायतां सर्वदोषघ्नं नमाम्यन्दुं मुमुर्मुहुः। श्वेताम्बरधरः श्वेतवपुः किरीटी स्वेद्युतिर्दण्डधरो दिबाहु। चन्द्रो मृतात्मा वरदः शुशाङ्कः श्रेयासि मध्यं प्रदातु देवः। दधि सङ्केतुषाराभं क्षीरोदार्णवशम्भवम्। नमामि शशिनं सोमं शम्भुर्मुकुटभूषणम्। क्षीरसिन्धुसमुत्पन्नो रोहिणी सहितः प्रभुः। हरस्य मुकुटावासः बालचन्द्रे नमोऽस्तुते। सुधामयायतिकिरणः पोष्यन्तोषधीवनम्। सर्वानर्षहेतुं तं
नमामि सिन्धुनन्दनं राकेशं तारकेशं च रोहिणी प्रियसुन्दरं ध्यायतां सर्वदोषघ्नं नमामिन्दुं मुमुर्मुहुः श्वेताम्बरधरः श्वेतवपुः किरीटी श्वेद्युतिर्दण्डधरो दिबाहु चन्द्रो मृतात्मा वरदः शुशाङ्कः श्रेयासि मध्यं प्रदातु देवः दधि शङ्खतुषाराभं क्षीरोदार्णवसम्भवं नमामि शशिनं सोमं शम्भुर्मुकुटभूषणं क्षीरसिन्धुसमुत्पन्नो रोहिणीसहितः प्रभुः हरस्य मुकुटावासः बालचन्द्रे नमोऽस्तु ते सुधामयायतिकिरणः पोष्यन्तोषधीवनं सर्वानर्षहेतुं तं नमामि सिन्धुनन्दनं राकेशं तारकेशं च रोहिणी प्रियसुन्दरं ध्यायतां सर्वदोषघ्नं नमामिन्दुं मुमुर्मुहुः श्वेताम्बरधरः श्वेतवपुः किरीटी श्वेद्युतिर्दण्डधरो दिबाहु चन्द्रो मृतात्मा वरदः शुशाङ्कः श्रेयासि मध्यं प्रदातु देवः दधि शङ्खतुषाराभं क्षीरोदार्णवसम्भवं नमामि शशिनं सोमं शम्भुर्मुकुटभूषणं क्षीरसिन्धुसमुत्पन्नो रोहिणीसहितः प्रभुः हरस्य मुकुटावासः बालचन्द्रे नमोऽस्तु ते सुधामयायतिकिरणः पोष्यन्तोषधीवनं सर्वानर्षहेतुं तं नमामि सिन्धुनन्दनं राकेशं तारकेशं च रोहिणी प्रियसुन्दरं ध्यायतां सर्वदोषघ्नं नमामिन्दुं मुमुर्मुहुः श्वेताम्बरधरः श्वेतवपुः किरीटी श्वेद्युतिर्दण्डधरो दिबाहु चन्द्रो मृतात्मा वरदः शुशाङ्कः श्रेयासि मध्यं प्रदातु देवः दधि शङ्खतुषाराभं क्षीरोदार्णवसम्भवं नमामि शशिनं सोमं शम्भुर्मुकुटभूषणं क्षीरसिन्धुसमुत्पन्नो रोहिणीसहितः प्रभुः हरस्य मुकुटावासः बालचन्द्रे नमोऽस्तु ते सुधामयायतिकिरणः पोष्यन्तोषधीवनं सर्वानर्षहेतुं तं नमामि सिन्धुनन्दनं राकेशं तारकेशं च रोहिणी प्रियसुन्दरं ध्यायतां सर्वदोषघ्नं नमामिन्दुं मुमुर्मुहुः श्वेताम्बरधरः श्वेतवपुः किरीटी श्वेद्युतिर्दण्डधरो दिबाहु चन्द्रो मृतात्मा वरदः शुशाङ्कः श्रेयासि मध्यं प्रदातु देवः दधि शङ्खतुषाराभं क्षीरोदार्णवसम्भवं नमामि शशिनं सोमं शम्भुर्मुकुटभूषणं क्षीरसिन्धुसमुत्पन्नो रोहिणीसहितः प्रभुः हरस्य मुकुटावासः बालचन्द्रे नमोऽस्तु ते सुधामयायतिकिरणः पोष्यन्तोषधीवनं सर्वानर्षहेतुं तं नमामि सिन्धुनन्दनं राकेशं तारकेशं च रोहिणी प्रियसुन्दरं ध्यायतां सर्वदोषघ्नं नमामिन्दुं मुमुर्मुहुः श्वेताम्बरधरः श्वेतवपुः किरीटी श्वेद्युतिर्दण्डधरो दिबाहु चन्द्रो मृतात्मा वरदः शुशाङ्कः श्रेयासि मध्यं प्रदातु देवः दधि शङ्खतुषाराभं क्षीरोदार्णवसम्भवं नमामि शशिनं सोमं शम्भुर्मुकुटभूषणं क्षीरसिन्धुसमुत्पन्नो रोहिणीसहितः प्रभुः हरस्य मुकुटावासः बालचन्द्रे नमोऽस्तु ते सुधामयायतिकिरणः पोष्यन्तोषधीवनं सर्वानर्षहेतुं तं नमामि सिन्धुनन्दनं राकेशं तारकेशं च रोहिणी प्रियसुन्दरं ध्यायतां सर्वदोषघ्नं नमामिन्दुं मुमुर्मुहुः श्वेताम्बरधरः श्वेतवपुः किरीटी श्वेद्युतिर्दण्डधरो दिबाहु चन्द्रो मृतात्मा वरदः शुशाङ्कः श्रेयासि मध्यं प्रदातु देवः दधि शङ्खतुषाराभं क्षीरोदार्णवसम्भवं नमामि शशिनं सोमं शम्भुर्मुकुटभूषणं क्षीरसिन्धुसमुत्पन्नो रोहिणीसहितः प्रभुः हरस्य मुकुटावासः बालचन्द्रे नमोऽस्तु ते
सुधामयायतिकीर्णः पोष्यन्तोषधीवनं सर्वानर्षहेतुं तं नमामि सिन्धुनन्दनं राकेशं तारकेशं च रोहिणी प्रियसुन्दरं ध्यायतां सर्वदोषघ्नं नमामिन्दुं मुमुर्मुहुः श्वेताम्बरधरः श्वेतवपुः किरीटी श्वेद्युतिर्दण्डधरो द्विबाहुः चन्द्रो मृतात्मा वरदः शुशाङ्कः श्रेयासि मध्यं प्रदातु देवः दधि शङ्खतुषाराभं क्षीरोदार्णवसम्भवं नमामि शशिनं सोमं शम्भुर्मुकुटभूषणं क्षीरसिन्धुसमुत्पन्नो रोहिणीसहितः प्रभुः हरस्य मुकुटावासः बालचन्द्रे नमोऽस्तुते सुधामयायतिकीर्णः पोष्यन्तोषधीवनं सर्वानर्षहेतुं तं नमामि सिन्धुनन्दनं राकेशं तारकेशं च रोहिणी प्रियसुन्दरं ध्यायतां सर्वदोषघ्नं नमामिन्दुं मुमुर्मुहुः श्वेताम्बरधरः श्वेतवपुः किरीटी श्वेद्युतिर्दण्डधरो द्विबाहुः चन्द्रो मृतात्मा वरदः शुशाङ्कः श्रेयासि मध्यं प्रदातु देवः दधि शङ्खतुषाराभं क्षीरोदार्णवसम्भवं नमामि शशिनं सोमं शम्भुर्मुकुटभूषणं क्षीरसिन्धुसमुत्पन्नो रोहिणीसहितः प्रभुः हरस्य मुकुटावासः बालचन्द्रे नमोऽस्तुते सुधामयायतिकीर्णः पोष्यन्तोषधीवनं सर्वानर्षहेतुं तं नमामि सिन्धुनन्दनं राकेशं तारकेशं च रोहिणी प्रियसुन्दरं ध्यायतां सर्वदोषघ्नं नमामिन्दुं मुमुर्मुहुः श्वेताम्बरधरः श्वेतवपुः किरीटी श्वेद्युतिर्दण्डधरो द्विबाहुः चन्द्रो मृतात्मा वरदः शुशाङ्कः श्रेयासि मध्यं प्रदातु देवः दधि शङ्खतुषाराभं क्षीरोदार्णवसम्भवं नमामि शशिनं सोमं शम्भुर्मुकुटभूषणं क्षीरसिन्धुसमुत्पन्नो रोहिणीसहितः प्रभुः हरस्य मुकुटावासः बालचन्द्रे नमोऽस्तुते सुधामयायतिकीर्णः पोष्यन्तोषधीवनं सर्वानर्षहेतुं तं नमामि सिन्धुनन्दनं राकेशं तारकेशं च रोहिणी प्रियसुन्दरं ध्यायतां सर्वदोषघ्नं नमामिन्दुं मुमुर्मुहुः श्वेताम्बरधरः श्वेतवपुः किरीटी श्वेद्युतिर्दण्डधरो द्विबाहुः चन्द्रो मृतात्मा वरदः शुशाङ्कः श्रेयासि मध्यं प्रदातु देवः दधि शङ्खतुषाराभं क्षीरोदार्णवसम्भवं नमामि शशिनं सोमं शम्भुर्मुकुटभूषणं क्षीरसिन्धुसमुत्पन्नो रोहिणीसहितः प्रभुः हरस्य मुकुटावासः बालचन्द्रे नमोऽस्तुते सुधामयायतिकीर्णः पोष्यन्तोषधीवनं सर्वानर्षहेतुं तं नमामि सिन्धुनन्दनं राकेशं तारकेशं च रोहिणी प्रियसुन्दरं ध्यायतां सर्वदोषघ्नं नमामिन्दुं मुमुर्मुहुः श्वेताम्बरधरः श्वेतवपुः किरीटी श्वेद्युतिर्दण्डधरो द्विबाहुः चन्द्रो मृतात्मा वरदः शुशाङ्कः श्रेयासि मध्यं प्रदातु देवः दधि शङ्खतुषाराभं क्षीरोदार्णवसम्भवं नमामि शशिनं सोमं शम्भुर्मुकुटभूषणं क्षीरसिन्धुसमुत्पन्नो रोहिणीसहितः प्रभुः हरस्य मुकुटावासः बालचन्द्रे नमोऽस्तुते सुधामयायतिकीर्णः पोष्यन्तोषधीवनं सर्वानर्षहेतुं तं नमामि सिन्धुनन्दनं राकेशं तारकेशं च रोहिणी प्रियसुन्दरं ध्यायतां सर्वदोषघ्नं नमामिन्दुं मुमुर्मुहुः श्वेताम्बरधरः श्वेतवपुः किरीटी श्वेद्युतिर्दण्डधरो द्विबाहुः चन्द्रो मृतात्मा वरदः शुशाङ्कः श्रेयासि मध्यं प्रदातु देवः दधि शङ्खतुषाराभं क्षीरोदार्णवसम्भवं नमामि शशिनं सोमं शम्भुर्मुकुटभूषणं क्षीरसिन्धुसमुत्पन्नो
रोहिणी सहितः प्रभुः हरस्य मुकुटावासः बालचन्द्रे नमोऽस्तुते सुधामयायति किरणः पोष्यन्तोषधीवनं सर्वानर्षहेतुं तं नमामि सिन्धुनन्दनं राकेशं तारकेशं च रोहिणी प्रियसुन्दरं ध्यायतां सर्वदोषघ्नं नमामिन्दुं मुमुर्मुहुः श्वेताम्बरधरः श्वेतवपुः किरीटी स्वेद्युतिर्दण्डधरो दिबाहुः चन्द्रो मृतात्मा वरदः शुशाङ्कः श्रेयासि मध्यं प्रदातु देवः दधि शङ्खतुषाराभं क्षीरोदार्णवसम्भवं नमामि शशिनं सोमं शम्भुर्मुकुटभूषणं क्षीरसिन्धुसमुत्पन्नो रोहिणी सहितः प्रभुः हरस्य मुकुटावासः बालचन्द्रे नमोऽस्तुते सुधामयायति किरणः पोष्यन्तोषधीवनं सर्वानर्षहेतुं तं नमामि सिन्धुनन्दनं राकेशं तारकेशं च रोहिणी प्रियसुन्दरं ध्यायतां सर्वदोषघ्नं नमामिन्दुं मुमुर्मुहुः श्वेताम्बरधरः श्वेतवपुः किरीटी स्वेद्युतिर्दण्डधरो दिबाहुः चन्द्रो मृतात्मा वरदः शुशाङ्कः श्रेयासि मध्यं प्रदातु देवः दधि शङ्खतुषाराभं क्षीरोदार्णवसम्भवं नमामि शशिनं सोमं शम्भुर्मुकुटभूषणं क्षीरसिन्धुसमुत्पन्नो रोहिणी सहितः प्रभुः हरस्य मुकुटावासः बालचन्द्रे नमोऽस्तुते सुधामयायति किरणः पोष्यन्तोषधीवनं सर्वानर्षहेतुं तं नमामि सिन्धुनन्दनं राकेशं तारकेशं च रोहिणी प्रियसुन्दरं ध्यायतां सर्वदोषघ्नं नमामिन्दुं मुमुर्मुहुः श्वेताम्बरधरः श्वेतवपुः किरीटी स्वेद्युतिर्दण्डधरो दिबाहुः चन्द्रो मृतात्मा वरदः शुशाङ्कः श्रेयासि मध्यं प्रदातु देवः दधि शङ्खतुषाराभं क्षीरोदार्णवसम्भवं नमामि शशिनं सोमं शम्भुर्मुकुटभूषणं क्षीरसिन्धुसमुत्पन्नो रोहिणी सहितः प्रभुः हरस्य मुकुटावासः बालचन्द्रे नमोऽस्तुते सुधामयायति किरणः पोष्यन्तोषधीवनं सर्वानर्षहेतुं तं नमामि सिन्धुनन्दनं राकेशं तारकेशं च रोहिणी प्रियसुन्दरं ध्यायतां सर्वदोषघ्नं नमामिन्दुं मुमुर्मुहुः इति श्री चन्द्रमस्तोत्रम् श्री चन्द्रार्पणमस्तु। ओम श्री सोमाय नमः।